राजधान्यां नवदिल्ल्यां राष्ट्रीय जनतांत्रिक संयुतेः महत्वपूर्णम् उपवेशनम् 38 सहयोगिदलानि भवेयुः सम्मिलितानि। आगामि सामान्य निर्वाचनानां रणनीतिः भवेत् तत्र सिद्धा। बेंगलुरुनगरे विपक्षिदलानाम् अपि उपवेशनम् अद्य 24 दलानि प्रायः संघटनार्थं करिष्यन्ति मन्थनम्। भाजपादलेन उक्तं 10 वर्षाणां संयुक्त प्रगतिशील संयुतेः भ्रष्टाचारान् गोपयितुं निर्मीयमानम् अस्ति संघटनम्। पोर्ट ब्लेयर स्थले वीर सावरकर अन्ताराष्ट्रिय विमानपत्तनस्थलस्य नवम् एकीकृतं स्थात्रभवनम् उद्घाटयिष्यति प्रधानमन्त्री। स्थानीय स्तरे आजीविका सर्जनेन क्षेत्रीयार्थव्यवस्था भविष्यति सुदृढ़ा। गांधीनगरे प्रवर्तते G20 देशानां वित्तमन्त्रिणां केन्द्रीय बैंक प्रमुखाणां च उपवेशनम्। अद्यास्ति द्वितीयं दिनम्। उपवेशनात् पृथक् अनेकैः देशैः सह भवेयुः द्विपक्षीयानि उपवेशनानि। रूस देशेन कालासागर स्थूलान्न निर्यात संधिः निरस्ता। संयुक्त राष्ट्र महासचिवः प्रकटितवान् खेदम्। संयुक्त राष्ट्र सुरक्षा परिषदा कृतं खाद्य संकटावरोधाय आवाहनम्। जेलेंस्की द्वारा तुर्की UN इत्यनयोः सहमतिवर्धनाय अभवत् पृच्छा। कोरिया ओपन सुपर 500 इत्येषा बैडमिंटन प्रतियोगिता अद्य भवेत् समारब्धा। भारतदलं 33 सदस्येन दलेन सह क्रीडाङ्गणं प्रविशेत्। PV सिन्धुः किदाम्बी श्रीकान्तः इत्यनयोः समीपे अस्ति ऐषमः पदक शुष्कता समाप्तेः अवसरः। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। आगामिनं लोकसभा निर्वाचनं निध्याय सकलानि प्रमुखदलानि सजवं सज्जायां संलग्नानि सन्ति। विपक्षिदलैः सममेव सत्तारूढं दलमपि रणनीतिनिर्माणे लग्नमस्ति। एतस्मिन्नेव क्रमे अद्य सायं राजधान्यां नवदिल्ल्यां राष्ट्रीय जनतांत्रिक संयुतिदलस्य महत्वपूर्णम् उपवेशनं समाचरिष्यते। अत्र 38 दलानि सम्मिलितानि भविष्यन्ति। दलानि अत्र निर्वाचनसम्बद्धेन रणनीतिनिर्माणनिर्णयेन सममेव विपक्षिदलमालक्ष्य अपि विचारं करिष्यन्ति। उपवेशनात् प्राक् भाजपादलस्य राष्ट्रीय अध्यक्षः JP नड्डाः राष्ट्रीय जनतांत्रिक संयुतिदलम् आदर्श संघटनत्वेन प्रतिपादितवान्। आगामि लोकसभा निर्वाचनात् प्राक् विपक्षिदलं नवमहासंघटनस्य प्रारूपनिर्माणे लग्नमस्ति। अत्र क्रमे अद्य बेंगलुरुनगरे विपक्षिदलानाम् उपवेशनं समाचरिष्यते। अत्र प्रायः 24 दलानि सहभागितां समाचरन्ति। उपवेशनस्य नेतृत्वं कांग्रेस दलं करोति। भाजपादलेन तावत् एतत् विपक्षोपवेशनम् अवसरवादत्वेन प्रतिपादितम् अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य पोर्ट ब्लेयर स्थले वीर सावरकरान्ताराष्ट्रिय विमानपत्तनस्थलस्य नवम् एकीकृतं स्थात्रभवनम् उद्घाटयिष्यति। समारोहे सः दृश्यश्रव्यतन्त्रमाध्यमेन सम्मिलितः भविष्यति। भारतीय विमानस्थलप्राधिकरणेन प्रायः 10,7 कोटि मुद्रायाः व्ययेन स्थात्रस्य निर्माणकार्यं सम्पादितमस्ति। यात्रिणां तत्र समेधमानं यातायातं निध्याय स्थात्रमिदं निर्मितमस्ति। भवनस्य संरचना 840 सहस्र वर्गमीटर मिते प्रकृत्या प्रेरिते क्षेत्रे निर्मिते एतस्मिन् स्थात्रे प्रतिवर्षं 50 लाख यात्रिणां क्षमतायाः सुविधा अस्ति। शङ्खाकार भवनमेतत् द्वीपसमुद्रेण प्रभावितमस्ति, यद्धि तस्मिन् क्षेत्रे पर्यटनस्य प्रवर्धने सहायकं सेत्स्यति। स्थानीय स्तरे आजीविका सर्जनेन क्षेत्रीयार्थव्यवस्था सुदृढ़ा भविष्यति। गुजरातस्य गांधीनगरे G20 समूह देशानां वित्तमन्त्रिणां केन्द्रीय बैंक प्रमुखाणां तृतीया मन्त्रणा प्रवर्तमाना अस्ति।
उपवेशनस्य द्वितीये दिने अद्य आयोक्ष्यमाणेषु सत्रेषु अन्ताराष्ट्रिय वित्तीय वास्तुकला, वित्तीय क्षेत्र, वित्तीय समावेशनादिषु विषयेषु विचारः भविष्यति। उपवेशनात् पृथक् अनेकैः देशैः समं द्विपक्षीयाः मन्त्रणाः अपि आयोजयिष्यन्ते। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अद्य नवदिल्ल्यां CRCS सहारा रिफंड पोर्टल इत्येतस्य वेब फलकस्य शुभारम्भं करिष्यति। सहकारिता मन्त्रालयेन संयुतेः अनन्तरं प्रधानमन्त्रिणः नरेन्द्रमोदिनः मार्गदर्शने अथ गृह सहकारिता मन्त्रिणः अमित शाहस्य नेतृत्वे देशे सहकार्यान्दोलनस्य सुदृढीकरणाय सहकारी समितेः सदस्यानां हितरक्षायै अनेके पदक्रमाः उत्थापिताः सन्ति। ध्येयं यत् सहारा समूहस्य सहकारी समितीनां प्रामाणिकेभ्यः उपभोक्तृभ्यः एतत् अन्तर्जालाधृतं वेबफलकं विकसितं कृतमस्ति। केरलस्य पूर्व मुख्यमंत्री अथ कांग्रेस दलस्य वरिष्ठः नेता ओमान चांडी एषः निधनं गतः। तस्य पुत्रेण स्वपितुः निधनसूचना प्रकाशिता अस्ति। कर्करोगेण पीडितः ओमान चांडी दीर्घकालात् उपचर्यमाणः आसीत्। भवद्भिः ज्ञेयं यत् चांडी द्विवारं केरलस्य मुख्यमन्त्रिरूपेण पदभारं सम्भालितवान् आसीत्। सः राज्यविधानसभायां पुथुपल्ली निर्वाचनक्षेत्रस्य प्रतिनिधित्वं करोति स्म। भाजपेति दलस्य वरिष्ठः नेता पूर्व केन्द्रीय मन्त्री च रविशंकर प्रसादः दिल्ली प्रदेशस्य मुख्यमन्त्रिणं अरविन्द केजरीवालं, पश्चिमबंगालस्य मुख्यमन्त्रिपदासीनां ममता बनर्जी इत्येताम् अथ कांग्रेस नेत्रीन् आलक्ष्य आलोचनां कृतवान्। सः उक्तवान् यत् दिल्लीवासिनः जलप्लवस्थितौ परित्यज्य अरविन्द केजरीवालः बेंगलुरु नगरं प्रति गतः। जब दिल्ली के लोग बाढ़ के पानी से निकलने के लिए परेशान हैं, बेहाल हैं, और तो और पीने के पानी के लिए भी परेशान हैं, अरविंद केजरीवाल जी आपका काम है ना कि अभी आप फील्ड में रहते, आंसू पोंछते, कैसे व्यवस्था जल्दी व्यवस्थित हो, यहाँ के लोगों को एक प्रकार से सुविधा मिले, राहत मिले, तो आप चले गए बेंगलुरु। ये दूसरी बहुत पीड़ा की बात है कि कांग्रेस पार्टी ने अभी तक दिल्ली के बाढ़ पर कुछ नहीं कहा, एक शब्द नहीं कहा। रविशंकर प्रसादः दिल्ल्यां जलप्लवे, बंगालहिंसायाम् अथ च भ्रष्टाचार प्रकरणे अपि कांग्रेस दलस्य मौनस्थितौ अपि प्रश्नान् अकरोत्। दिल्ली के बाढ़ के डूबे लोगों पर कांग्रेस पार्टी खामोश, कुव्यवस्था पर, बंगाल में लोकतंत्र की हत्या के ऊपर ममता की तानाशाही और निरंकुशता पर कांग्रेस पार्टी और सीपीएम सीपीआई खामोश, तमिलनाडु के स्पष्ट भ्रष्टाचार पर भी खामोश। यही अवसरवादी गठबंधन मिल रहा है बेंगलुरु में। संयुक्त राज्य अमेरिकातः भारतस्य 5,000 पुरावशेषाः शीघ्रमेव भारतम् आनेष्यन्ति। संयुक्त राज्य अमेरिकायाः न्यूयॉर्क स्थिते भारतीय महावाणिज्यदूतावासे एतेभ्यः निषिद्धमार्गेण नीतेभ्यः पुरावशेषेभ्यः विशिष्टः कश्चन प्रत्यावर्तन समारोहः आयोजितः। एतस्मिन् अवसरे संयुक्त राज्य अमेरिकायां भारतस्य राजदूतः तरनजीत सिंह संधुः विशेष सहयोगाय समर्थनाय च तेभ्यः धन्यवादभावं प्रकटितवान्। सः उक्तवान् यत् भारतवासिभ्यः एते अवशेषाः केवलं कलाकृतीनाम् अंशाः एव न सन्ति, अपितु भारतीयानां जीवितस्य रिक्थस्य संस्कृतेः च अभिन्नांशाः सन्ति। विगते मासे प्रधानमन्त्रिणः नरेन्द्रमोदिनः संयुक्त राज्य अमेरिकायाः ऐतिहासिक्याः राजकीययात्रायाः अवधौ देशयोः मिथः सांस्कृतिककलाकृतीनाम् अवैध नयनानयने अवरोधार्थं सहमतिपत्रं हस्ताक्षरितमासीत्। सहमतिपत्रान्तर्गतमेव एते पुरावशेषाः भारताय समर्पिताः सन्ति। सर्वाः 5,000 संख्याकाः प्राचीनकलाकृतयः भारते तासाम् उत्पत्तिसन्दर्भे
व्यापकभौगोलिकविस्तारस्य प्रतिनिधित्वं कुर्वन्ति। अवधानयोग्यम् एतत् यत् एतासु कलाकृतिषु 47 संख्याकाः भारतस्य पूर्ववर्तिभागात्, 27 दक्षिणवर्तिभागात्, 22 मध्यभारतात्, 6 उत्तरभारतात् अथ च 3 भारतस्य पश्चिमवर्तिभागात् सन्ति। रूसदेशेन घोषणा कृता यत् सः कालासागर इत्येतं मार्गमाश्रित्य यूक्रेन देशाय स्थूलान्ननिर्यातेन सम्बद्धे निर्णये सहभागितां नैव करिष्यति। क्रेम्लिन् स्थलस्य प्रवक्ता दिमित्री पेस्कोव इत्येषः उक्तवान् यत् रूसदेशेन सम्बद्धस्य कालासागर इत्येतस्य ज्ञापनसम्बद्धस्य सन्धेः कतिपयनिर्णयाः साम्प्रतं यावत् नैव प्रवर्तिताः सन्ति, अतः एतस्य प्रभावः समाप्तः सञ्जातः। सः उक्तवान् यत् रूसदेशस्य अभियाचनायाः पूर्तेः अनन्तरमेव सः पुनरेकवारम् अत्र सन्धिनिर्णये सहभागितां करिष्यति इति। संयुक्तराष्ट्रमहासचिवः एंटोनियो गुटेरस इत्येषः कालासागर स्थूलान्ननिर्यातोपक्रमम् अधिकृत्य रूसद्वारा सहभागितावसाननिर्णये दुःखम् अभिव्यक्तवान्। सः कथितवान् यत् रूसदेशस्य एतेन निर्णयेन अधिविश्वं कोटिशः जनजीवनं सङ्कटापन्नं भविष्यति। सममेव तेन प्रतिपादितं यत् रूसदेशस्य एषः पदक्रमः संयुक्तराष्ट्रस्य वैश्विकखाद्यसुरक्षामूल्यस्थिरतां समेधितुं विधीयमानाः प्रयासाः यथावस्थमेव प्रवर्तिष्यति। कोरिया ओपन सुपर 500 बैडमिंटन इत्येषा प्रतियोगिता अद्य प्रारभते। एतस्यां प्रतियोगितायां भारतस्य 33 क्रीडकाः क्रीडिष्यन्ति। प्रतियोगितायाः पूर्वं प्रथमे दिने पुरुषयुगलद्वन्द्वे चिराग शेट्टी, सात्विक साईराज, रिंकी रेड्डी इत्येतत् अथ MR अर्जुन ध्रुव कपिला इत्येतत् भारतीयं युगलद्वयं खेलिष्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।